अग्रे गुवो अग्रे पुवाः अग्र इममद्य यज्ञन्न यतशुधातै यज्ञपौतं देवायुवम् युष्मा इन्द्रो ये यूयमिन्द्रमवृणीध्वम् वृत्रतुर्ये प्रोक्षितास्थ अग्नये तवाजुष्टं प्रोक्षाम्यग्निशोमाभ्यां तवाजुष्टं प्रोक्षामि दैव्याय कर्मणे शुन्धध्वं देवयज्यायै यद्वो शुद्धः पराजघानै तदवस्तच्छन्धामि तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तु ते यन्द्विष्मो यश्च नो द्वेष्टितमेषाञ्जम्भे दद्मा हरिः ओम्। ओम नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अयिमान्याः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितायाः शतकाव्य व्याख्यानमालायाः सभापतयः अस्माकं समेषां गुरवः प्रातस्मरणीयाः भारतमातुः योग्यपुत्रेषु अन्यतमाः बहूनां विश्वविद्यालयानां कुलपतिचराः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः अस्माकम् आचार्याः हरेकृष्ण सत्पथि महोदयाः तेषां चरणकमलयोः आदौ अहं प्रणतिततिः विनिवेदयामि। भवन्तः सर्वे जानन्ति तेषाम् आशीर्वादेन तेषाम् अनुकम्पया अयं कार्यक्रमः प्रचलति इति हेतोः कार्यक्रमस्य प्रारम्भे तेषां चरणकमलयोः आदौ अहं प्रणतिततिं विनिवेदयामि अपि च तेषां स्वागतं करोमि अत्र कार्यक्रमे। पुनश्च कार्यक्रमस्य प्रारम्भे जे प्रति रविवासरम् अस्माभिः सह संयोजिताः सन्त वैदिक मंगलाचरणं कुर्वन्ति ते भवन्ति अस्माकम् अनुजकल्पाः दुर्गाशरणरथ महोदयाः तेषामपि अत्र कार्यक्रमे स्वागतं करोमि। जेषाम् अनुप्रेरणया जेषाम् उद्यमेन अयं कार्यक्रमः प्रचलति ते भवन्ति अस्माकं समन्वयक महोदयाः आशु कवयः प्रसिद्धाः आलङ्कारिकाः नैकेषु शास्त्रेषु कृतभूरि परिश्रमाः आचार्याः बुद्धेश्वर षडङ्गी महोदयाः छात्राणां कृते दत्तप्राणाः छात्राणाम् उपकारार्थं ते सदैव जतमानाः भवन्ति इति हेतोः तेषां महोदयानाम् अत्र कार्यक्रमस्य प्रारम्भे अहं स्वागतं करोमि। पुनश्च अद्य अस्माकम् आमन्त्रणं स्वीकृत्य जे आधारपुरुषत्वेन विराजन्ते ते भवन्ति राजस्थानप्रदेशे अवस्थितस्य सर्वकारीय स्नातकोत्तर महाविद्यालयस्य आचार्याः पूर्णचंद्र उपाध्याय महोदयाः तेषाम् अत्र स्वागतं करोमि। तेषां मुखारविन्दात् वयम् अद्य शृणुम आचार्य राधावल्लभ त्रिपाठी कृतकाव्येषु गवेषणाधाराः। भवन्तः सर्वे जानन्ति कार्यक्रमस्य प्रारम्भे अस्माकम् आचार्याः अस्माकं सभापतयः अस्माकं कृते आशीर्वादं प्रयच्छन्ति। अद्य ते कार्यव्यस्ताः सन्ति इति हेतोः तेषां महोदयानां कृते अनुरोधं करोमि ते कृपया अस्य कार्यक्रमस्य अस्माकं समेषां कृते आशीर्वचनपुरस्सरम् अस्य कार्यक्रमस्य उद्देश्यं कार्यक्रमस्य बीजम् अस्मिन् विषये प्रास्ताविकं ते प्रस्तुवन्तु इति आचार्यः। सर अछन्ति तो बालेश्वर तर्हि जावत् यावत्कालपर्यन्तम् अस्माकं सभापतयः नागच्छन्ति तावत्पर्यन्तम् अहम् अत्र उपस्थितेभ्यः सर्वेभ्यः
स्वागतं व्याहरामि। अत्र अस्माभिः सह संयोजिताः सन्ति धनञ्जय भंज महोदयः, पुनश्च गंगाधर मेहर विश्वविद्यालयतः संयोजिताः सन्ति डॉक्टर सोनेली देई महोदयः। तत्र झारखंडतः संयोजिताः सन्ति गतिकृष्ण पाणिग्राही महोदयः, पुनश्च कुलदीप सिंह महोदयः अस्माभिः सह संयोजिताः सन्ति। केरला प्रदेशतः संयोजिताः सन्ति नारायण नंबूदरी महोदयः। अपि च अत्र अस्माभिः सह संयोजिताः सन्ति सावित्री सत्पथी महोदयः, सुखदेव दास महोदयः अस्माभिः सह संयोजिताः सन्ति। एतेषां समेषाम् आदौ अहं कार्यक्रमस्य प्रारम्भे स्वागतं करोमि। अपि च अस्माकं बहवः शोधछात्राः रायगंज विश्वविद्यालयतः संयोजिताः सन्ति। अत्र विश्वनाथ महातो अस्ति, यत्किमपि रेकर्डिंग इत्यादिकं कार्यक्रमं भवति तस्य रेकर्डिंग स करोति इति हेतु तस्यापि अहम् अत्र स्वागतं करोमि। इदानीं मन्ये अस्माकम् आचार्याः अत्र संयोजिताः सन्ति, शृण्वन्ति इति हेतोः आचार्याणां कृते अयं मम अनुरोधः, ते कृपया अस्माकं समेषां कृते आशीर्वचन पुरस्सरम् अस्य कार्यक्रमस्य उद्देश्यं रहस्यं प्रतिपादयन्तु इति। पुଣି ମାନେ ये सारे लैप करी ଯାଇଛନ୍ତି। हां ना କଥା हेले बेटे को जॉइन करছি ठीक है। अच्छा इदानीम् अस्माकम् आचार्याः संयोजिताः सन्ति अस्माभिः सह, अतः आचार्याः अनुरुध्यन्ते अस्माकं समेषां कृते आशीर्वचन पुरस्सरम् अस्य कार्यक्रमस्य उद्देश्यं रहस्यं प्रतिपादयन्तु इति। आचार्याः हाँ धन्यवादाः प्रशांत महला महोदयाः बुद्धेश्वर महोदयानां कृते अपि धन्यवादाः। ये संयुक्ताः सन्ति तेभ्यः सर्वेभ्यः नमो नमः। दुर्गाशरणरथ महोदयेन अस्य अधिवेशनस्य श्रीगणेशः वेदपाठद्वारा कृतः, अतः ते धन्यवादाः। ते तु सम्प्रति शंकराचार्यस्य दक्षिणाम्नाय मठे शंकराचार्यस्य सविधे विद्यन्ते, तत्र साहाचार्यरूपेण तत्रापि योगदानं कृत्वा पाठयन्ति। अस्माकं व्यासश्री परिवारस्य एतदेव महत्वपूर्णं योगदानम् इति अहं कथयिष्यामि। भवतु सर्वे अस्माकं परिवारस्य सदस्याः सर्वेभ्यः पुनरेकवारं नमो नमः। अद्य अस्माकं आधारपुरुषरूपेण ये योगदानं कुर्वन्ति ते महान्तः विद्वांसः अस्माकं सर्वेषु सत्रेषु ते निष्ठापरायणाः सन्तः एव योगदानं कुर्वन्ति, संयुक्ताः भवन्ति। ते भवन्ति आचार्य पूर्णचन्द्र उपाध्याय महोदयाः, राजस्थान प्रदेशस्य एकस्मिन् सर्वकारी महाविद्यालये यः विषयः अस्ति सोऽपि विषयः सर्वेषामेव रुचिकरः विषयः, सर्वेषाम् उत्साहदायकः विषयः। भारतवर्षे ये प्रसिद्धाः कवयः, समीक्षकाः, नाट्यकाराः तथा अनुवादकाः, प्रतिभावन्तः विद्वांसः राधावल्लभ त्रिपाठी महोदयाः, तेषां काव्य कृतिषु गवेषणाधारा इति विषयम् आधारीकृत्य पूर्णचन्द्र उपाध्याय महोदयाः भाषणं स्वकीयं भाषणं प्रदास्यन्ति। आधुनिक संस्कृत साहित्यस्य दशा दिशा विषये यदा वयम् आलोचयामः तदा जेषां कवीनां वा लेखकानां नामग्रहणं विना एतत् पर्यालोचनं सम्पूर्णं न भवति। तेषु विद्वत्सु राधावल्लभ त्रिपाठी महोदयाः अग्रगण्याः भवन्ति। आधुनिक युगे तेषां
लेखनी सर्वत्र एव तत्र प्रसारिता विद्यते। तैः काव्यानि लिखितानि, नाटकानि लिखितानि, प्रबन्धाः अपि लिखिताः, कथाः अपि लिखिताः, बहूनां ग्रन्थानाम् अनुवादः अपि कृतः। पुनश्च अनेकेषां कवीनां काव्यकविता प्रसङ्गे समीक्षा अपि तैः कृता। शताधिकग्रन्थानां ते रचयितारः भवन्ति। अस्माकं सर्वेषां पूज्याः ऐषमः इतः पूर्वं ते केन्द्र साहित्य अकादेमी पुरस्कारेण विभूषिताः आसन्, परन्तु ऐषमः ते अस्माकं बालसाहित्यस्य कृते अपि स्वकीयं पुरस्कारं प्राप्तवन्तः। तेषाम् उपन्यासरचना, गद्यकाव्यरचना सर्वदा एव प्रचलति। तेषां काव्यसृष्टिद्वारा साम्प्रतिकं संस्कृतवाङ्मयमेव समृद्धियुक्तं भवति। एतदर्थं यदा तेभ्यः वयं सर्वे प्रणामान् विनिवेदयामः, तेषां काव्यकृतिपरम्पराम् आधारीकृत्य गवेषणाधारा प्रसङ्गे ये स्वकीयम् उपस्थापनं करिष्यन्ति पूर्णचन्द्र उपाध्याय महोदयाः, तेभ्यः अपि वयं कार्तज्ञं विनिवेदयामः। मम दृढविश्वासः अस्ति यत् ये अनुसन्धातारः विद्यार्थिनः श्रोतारः विद्यन्ते, ते सर्वे यदा अस्य विषयस्य उपरि आलोकपातं करिष्यन्ति उपाध्याय महोदयाः, तेन सर्वे एव व्यासश्री परिवारस्य संयुक्तसदस्याः उपकृताः लाभान्विताः भविष्यन्ति। अत्र कश्चन संशयोऽपि नास्ति। अतः सर्वैः सावधानैर्भाव्यं, सावधानतया एव सर्वे शृण्वन्तु। अद्यतनम् इदम् अधिवेशनं तत्र सफलं भवतु, विना विघ्नेन एव अस्माकं तत्र समाप्तं भवतु। उपाध्याय महोदयानां भाषणं तु अतीव रुचिकरं भवति। ते तु महान्तः विद्वांसः, आधुनिक काव्यक्षेत्रे, संस्कृत काव्यक्षेत्रे तेषां महती गतिर्विद्यते। अतः पुनरेकवारं सर्वेभ्यः नमो वाकं विनिवेद्य, पुनः ये अस्माकं कनिष्ठाः विद्यार्थिनः, अध्यापकाः, गवेषणारताः अनुसन्धातारः विद्वांसः विद्यन्ते, तेभ्यः सर्वेभ्यः शुभाकाङ्क्षाः, शुभाशीर्वादं विनिवेद्य अस्माकं बुद्धेश्वर महोदयाः ये सूत्रधररूपेण कार्यं कुर्वन्ति, संयोजकरूपेण सर्वदा कार्यं कुर्वन्ति, महाला महोदयाः, तेभ्यः सर्वेभ्यः मम पक्षतः, सर्वेषां पक्षतः एव हार्दिकीं शुभेच्छां विनिवेद्य विरमामि विस्तरात्। धन्यवादाः, नमस्कारः। प्रणामः आचार्याः। वयं कृतकृत्याः। भवताम् आशीर्वचनेन वयं धन्याः। भवताम् आशीर्वचनं शिरसि निधाय वयम् अग्रे गच्छामः। यथा भवन्तः उक्तवन्तः, इदानीं ये तावत् संस्कृतं पठन्ति, संस्कृतविषये आलोचनं कुर्वन्ति, ते अवश्यम् आचार्यान् राधावल्लभत्रिपाठी महोदयान् जानन्ति। तेषाम् इदानीम् आधुनिकसंस्कृतसाहित्ये ते भवन्ति अद्वितीयः कवयः। आधुनिक काव्यकारेषु, नाट्यकारेषु, प्राबन्धिकेषु इमे भवन्ति अन्यतमाः। येषां काव्यानि, नाटकानि, प्रबन्धाः सर्वे संस्कृतज्ञाः पठन्ति। अत्र नास्ति संशयस्य लेशः। शताधिककाव्यानां रचयितारः, पुनश्च केन्द्रीय साहित्य अकादेमी पुरस्कारम् इमे प्राप्तवन्तः। बालसाहित्ये अपि येषां महती रुचि वर्तते, यथा भवन्तः उक्तवन्तः। अतः भवतां चरणकमलयोः साधुवादं, कृतज्ञतां, प्रणतिततिं विनिवेद्य अग्रे वयं गच्छामः, प्रकृतम् अनुसरामः। यथा भवन्तः सर्वे ज्ञातवन्तः, श्रुतवन्तश्च, अद्य अस्माकं ये आधारपुरुषाः भवन्ति ते भवन्ति अस्माकं समेषां परिचिताः पूर्णचन्द्र उपाध्याय महोदयाः। इमे राजस्थानप्रदेशे बुन्दी इत्याख्ये स्थाने
सर्वकारीय स्नातकोत्तर महाविद्यालये इमे आचार्याः सन्ति। अतः अस्माकम् आमन्त्रणं स्वीकृत्य अद्य अस्माभिः सह संयोजिताः सन्ति। तेषाम् आलोच्य विषय वर्तते आचार्य राधावल्लभ त्रिपाठी कृतकाव्येषु गवेषणाधाराः। आचार्याः अनुरुध्यन्ते, कृपया भवन्तः उपस्थापनं कुर्वन्तु भवतां विषयम्। आचार्य। नमो नमः। श्रूयते? ध्वनि श्रूयते मौला महोदय? श्रूयते श्रूयते। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। वन्दे गुरुपरम्पराम्। वन्दे गुरुपरम्पराम्। महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रस्य शतदीप व्याख्यानमालायाः कार्यक्रमेषु तत्र अस्माकं ये खलु महर्षि वेद व्यास शोधकेन्द्रस्य सभापतयः अस्माकं सर्वेषां वन्दनीयाः पूज्याः सारस्वतसाधकाः विद्वत्सल्लजाः आचार्यप्रवराः बहूनां विश्वविद्यानां कुलपतयः परम्परया ये अस्माकं गुरवः ते भवन्ति प्रणम्याः। अस्माकम् आचार्याः हरेकृष्ण शतपथी महोदयाः अपि च उपस्थिताः गुरुमातरः सावित्री शतपथी महोदयाः अपि च तत्र कार्यक्रमस्य ये खलु समन्वयकाः आशुकवयः डॉक्टर बुद्धेश्वर सरंगी महोदयाः कार्यक्रमस्य संयोजकः न केवलम् अस्य व्याख्यानस्य अपि तु शतव्याख्यानमालायाः सर्वेषां कार्यक्रमाणां वा सर्वेषां व्याख्यानानां वा सम्पूर्ण व्याख्यानमालायाः ये संयोजकाः परमविद्वांसः आचार्याः प्रशान्तकुमार महला महोदयाः अपि च वेदपाठकर्तारः ये खलु दुर्गा चरण महोदयाः अपि च परममित्राणि अस्माकं धनञ्जय महोदयाः उपस्थिताः सर्वे विद्वांसः शोधार्थिनः अध्यापकाः आचार्याः प्राचार्याः विद्यार्थिनः ये खलु गुणलब्धाः सारस्वतसाधकाः कवयश्च तदत्र सर्वेषां चरणेषु मम प्रणतिततयः। नाहं तादृश यथा गुरुपादिः उक्तं कश्चन विद्वान् वर्तते अत्र नाहं विद्वान् अपि तु अहम् आत्मानं धन्यं मन्ये यत् ये खलु मम एव प्रत्यक्ष गुरवः तेषामेव उपरि किमपि अद्य वक्तव्यम् उपस्थापितव्यम् परन्तु एतेषां महत् व्यक्तित्वसम्पन्नानाम् आचार्यप्रवराणां विषये किम्बाहं वक्तुं शक्नोमि वा शक्नुयाम् यतोहि एते सूर्यसमाः यथा कालिदासस्य उक्ति वर्तते को सूर्य प्रभवंसः कोचाल्पविषयामपि एतेषु दुतरमोहादुरूपेणास्मि सागरम् तथैव अहम् आत्मानं मन्ये कथं मम अल्पमत्या कथं वा सागरोपमानम् एतादृशानां विद्वत्तल्लजानाम् आचार्याणां कविवराणाम् उपरि किमपि वक्तुं शक्नुयाम् यतोहि येषां ज्ञानं वैदुष्यं यादृशं विशालं वर्तते तादृशं ज्ञानपारावारं कोऽपि एतादृशे अल्पीयसि समये वा कालखण्डे तत्र प्रतिपादयितुं तथा सर्वथा दुष्करमिति मम मतिः वर्तते। भवन्तः जानन्ति अर्वाचीन संस्कृत जगति अर्वाचीन संस्कृत साहित्य जगति
ये खलु प्रथितयशसः सन्ति कवयः आचार्याः यथा इदानीमेव भारतायन महाकाव्यस्य ये खलु प्रणेतारः बहूनां काव्यानां रचयितारः अस्माकं गुरवः तत्र हरे कृष्ण सतपति महोदयाः सन्ति। तथैव देवाप्रसाद द्विवेदितः आरभ्य प्रभुनाथ द्विवेदी केशवदासः अपि च आचार्य अभिराज राजेन्द्र मिश्र हरिनारायण दीक्षितः वसुदेव माधवः एवं बहवः सन्ति विद्वांसः। तेषु विद्वत्सु अन्यतमः कविवरः वर्तते आचार्य राधावल्लभ। तत्र समकालिकः कवि अभिराज राजेन्द्र मिश्रोऽपि राधावल्लभस्य उपरि किमपि कथयति, तस्य प्रातिभ्यं तस्य वैदुष्यं तत्र प्रकटीकुर्वन् आचार्यः अभिराज राजेन्द्र मिश्रः कथयति यत् सागरीयः राधावल्लभः यायावरीय राजशेखरः तदेतस्याः उक्तेः तत्र प्रमाणितुं शक्यते आचार्य राधावल्लभस्य कीदृशं व्यक्तित्वं वर्तते। तथापि यथा निर्देश वर्तते आयोजकानां एताविधौ वा एताविधे एकस्मिन् कालखण्डे एव किमपि तदुपरि वक्तव्यं विषयः वर्तते। ये आचार्य राधावल्लभ तथा काव्येषु गवेषणाधारा अस्तु तावत् यथा निर्देश वर्तते तदनुसारम् अस्माभिः प्रवर्तितव्यम्। आचार्य राधावल्लभस्य व्यक्तित्वं कर्तृत्वं च तेषां परिचयः। आचार्य राधावल्लभ यदि अभिनवं कालिदासं को वा न जानाति सम्प्रति पिता च पण्डितः गोकुलप्रसाद त्रिपाठी नाम साम्येह पितरसौ आसीत् मध्यमपुत्रः आसीत् यस्य पितामहः रामप्रसाद त्रिपाठी। जनकः गोकुलप्रसाद त्रिपाठी आसीत् एकाधारेण सुरभारती हिंदी साहित्य मर्मज्ञ विद्वान्। स एव संस्कारः समागतः आचार्याणां राधावल्लभानां रक्तकणिकासु। मातृवात्सल्यरहितोऽसौ शिशुः पित्रा लालितः परिपोषितः अतः तु अंतर्मुखी वर्तते, परन्तु व्यक्तित्वमस्य सर्वथा अपूर्वं वर्तते। तदग्रे पश्यामः कीदृशं व्यक्तित्वं वर्तते एतेषां शिक्षा तत्र 65 उत्तर 19तमे सदीये मध्य प्रदेश माध्यमिक शिक्षा परीक्षायां विज्ञान विषयम् अवलम्ब्य प्रारब्धा। तत्र सर्वोच्चङ्कम् अवाप्यपि एतेनैव सन्तुष्टः, यतोहि भारतीय संस्कृतेः सुरभाषायाश्च यः संस्कारः एतेषां रक्तकणिकासु आसीत् तदवलम्ब्य एतैः संस्कृत शिक्षायां स्वकीयः प्रवेशः कृतः। अतः सागर विश्वविद्यालय एतैः आचार्याणां रामजी उपाध्याय वर्याणां ये खलु अस्माकं गुरुवर्याणां गुरवः सन्ति तेषां शिष्यत्वेन तत्र स्नातकोत्तर कक्षायां 70+1 संवत्सरे 62% न अधिक प्रतिशतम् अंकैः तत्र विश्वविद्यालये स्वर्णपदकम् अवाप्य तत्र स्नातकोत्तर परीक्षा उत्तीर्ण। तदनन्तरं तेषामेव मार्गनिर्देशनेन तत्र विद्यावारिधि उपाधि अपि प्राप्ता। संस्कृत कवियों के व्यक्तित्व के विकास इति विषयम् अवलम्ब्य विद्यावारिधि उपाधि सागर विश्वविद्यालयेन अवाप्ता। ततः परम् 81+1 संवत्सरे तत्र origin and development of theatre in ancient India इति विषयम् अवलम्ब्य डीलिट उपाधि अपि लब्धः। तदस्य आचार्य राधावल्लभस्य व्यक्तित्वं सागरोपमम् अनन्तं विशालम् उदात्तं गभीरं च। तत्र मितं च सारं च वचो हि वाग्मिता इति न्यायेन एते अत्यल्पं वदन्ति, परन्तु यथा
कालं यथा आवश्यकं भवति ते कथनेनैव पृष्ठतः गच्छन्ति। यदि कश्चित् सम्मुखं तिष्ठति सः चिन्तयति या अयं तु किमपि न वदति, परन्तु यतोहि तविहृदयोऽसौ अन्तः चिन्तयन् वर्तते, न केवलं किमपि तत्र चिन्तनस्य कारणं न किमपि व्यक्तित्वं वैयक्तिकं वर्तते, अपि तु समग्रस्य विश्वस्य विषये सः चिन्तयति। यथा यानारोहणे गच्छति यथा तथा स्वकीयकक्षे उपविशन् वर्तते, तदानीमपि एतस्य चिन्तनधारा प्रवर्तते काव्यधारारूपेण। साक्षात् मया प्रत्यक्षमेव अनुभूतः। तत्र कक्षासु अपि यदि कश्चन विद्यार्थी तत्र तिष्ठति तेषाम् आचार्यप्रवराणां ज्ञानं न भवति यदि कश्चित् विद्यार्थी वर्तते वा न। हेतु चक्षुंसि पाक्षिणि उन्मील्य एव ते पाठयन्तः सन्ति। यदि कश्चित् विद्यार्थी प्रश्नं पृच्छति तदा धारा प्रभावरूपेण गङ्गाधारा प्रस्फुटति इति अस्माकं प्रत्यक्ष अनुभूतिः वर्तते। एतेषां व्यक्तित्वं मन्ये वा अहम् एतत् कथयितुं नैव पृष्ठतः गच्छामि यत् यथा अस्माकं भगवतिना ते खलु प्राचीनकविवर्येण उक्तं तथैव वज्रादपि कठोराणि मृदूनि कुसुमादपि लोकोत्तराणं चेतंसि को विज्ञातुम् अर्हसि। अन्तः कोमलवत् बहिः तु नारिकेलवत् एतेषां व्यक्तित्वं वर्तते। यद्वा भवतु तत्र आचार्यवर्याणां यत् कार्यक्षेत्रं वर्तते तदुपरि अपि कश्चन प्रकाशः अस्माभिः प्रतिपादनीयः इति धिया पश्यामः। 17-19 ऐश्वर्यात् आरभ्य एतेषां सेवा प्रारब्धा इति कथयितुं शक्यते। यतोहि सागर विश्वविद्यालये तत्र संस्कृत विभागे यूजीसी शोधाध्येतावृत्ति अवाप्य एतैः 70-19 आरभ्य 70-19 तमं यावत् तत्र अध्यापकत्वं कृतं। ततः परं 71-19 आरभ्य 370-19 यावत् अनेन उदयपुरस्थ श्री मोहनलाल सुखाड़िया विश्वविद्यालय राजस्थान यत् वर्तते तत्र संस्कृत विभागे अध्यापकत्वेन तत्र सेवा प्रारब्धा। तदनन्तरं एते सागरं प्रति समागताः। तत्र सह आचार्यं पुनः आचार्य पदम् अवलम्ब्य 14-20 संवत्सरे एते सेवानिवृत्ताः अभवन् सागर विश्वविद्यालये। आचार्य त्रिपाठी वर्याणां सुशैक्षणिक प्रशासनिक गुणवत्तया सागर विश्वविद्यालयस्य संस्कृत विभागः तदीय सेवाकालावसरे तत्र नालन्दा विश्वविद्यालयस्य उपमा कर्तुं शक्यते। यतोहि त्रिपाठी वर्याणां बहुमुखी व्यक्तित्वम् अवलम्ब्य तदानीन्तन संस्कृत विभागः विविध शोध परियोजना अपरिगणित राष्ट्रीय अंतरराष्ट्रीय संगोष्ठी व्याख्यानमाला नाट्य प्रदर्शन नवोदित प्रतिभा समागम निरंतर सुचारु शैक्षणिक कार्यादीनां स्वस्थ वातावरणेन सुसमृद्ध संजातः। नैके गुणलब्धकाः छात्राः देशात् प्रदेशान्तरात् आगत्य तत्शिष्यत्वम् अवलम्ब्य कृतार्थाः संजाताः। अतः आचार्य राधावल्लभ त्रिपाठी वर्याणां व्यक्तित्वम् अनुपमं वर्तते। तद्विशदम् अत्र प्रतिपादयितुं विशदरूपेण प्रतिपादयितुं नैव शक्येत। एतत् स्थिरतण्डुलन्यायेन तत्र किमपि प्रतिपादयितुं शक्यते। विदेशयात्रा किंवा वदामः विदेशयात्रात्वेन एतैः तत्र बैंकाक, जापान, जर्मन, थाईलैंड, नेपाल, भूटान, कोलंबिया, बांग्लादेश इत्यादिषु बहुवारम् अतिथि आचार्यत्वेन तत्र गताः, अपि च तत्र गत्वा व्याख्यानं प्रदत्तवन्तः।
एतेषां विदेशया वैदेशिककार्ये अपि तत्र बहूनि कार्याणि शोधकार्याणि एतैः सम्पादितानि। एतेषां प्रशासनिकपदावस्थितिः तत्र संख्याधिष्ठाता विभागाध्यक्षस्य डॉक्टर हरिसिंह गौर विश्वविद्यालयस्य तत्र वरिष्ठतम आचार्यत्वेन एतैः नैकवारं भारः स्वीकृतः। सद्धि अनेन विश्वविद्यालयेन कलासंकायाधिष्ठातृत्वेन भारतीयं दीर्घकालिककार्यभारः गृहीतः। अपि च संस्कृतविभागाध्यक्षत्वेन स्वकीयं विभागीयं दायित्वम् अलङ्कुर्वता अनेन भाषाविज्ञान दृश्य सत्यादीनां हिंदी विभागस्य च नैकेषां विभागानाम् अध्यक्षमपि सम्पादित एतैः। अपि च एकाडेमिक् कौन्सिल् इति कार्यपरिषद् वर्तते विश्वविद्यालयस्य, तत्रापि एते समन्वयकाः आसन्। मध्यप्रदेश केन्द्रीय संस्कृतमण्डलस्य अध्यक्षमपि एतैः अलङ्कृतं वा स्वीकृतं। प्रभारी कुलपतित्वेन अपि नैकवारम् एते कुलपतेः भारः गृहीतः। अपि च स्थायी कुलपतित्वेन नवदेहलीस्थ मानव संसाधन मन्त्रालयादिन इदानीं यः खलु केन्द्रीय संस्कृत विश्वविद्यालयः वर्तते, पूर्वतनं नाम वर्तते राष्ट्रीय संस्कृत संस्थानं, तदस्य कुलपतित्वेन अष्टाधिकं द्विसहस्रतमतः त्रयोदशाधिकं द्विसहस्रं यावत् पञ्चवर्षाणि एते कुलपतित्वं स्वीकृतम् इति। अपि च नवदेहलीस्थ श्रीलाल बहादुर शास्त्रीय राष्ट्रीय संस्कृत विद्यापीठ इदानीमपि स केन्द्रीय विश्वविद्यालयः वर्तते। तस्याः संस्थायापि वा लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्यापि कुलपतेः अतिरिक्त प्रभारः एतैः गृहीतः। पुरस्कारः सम्मानाश्च किं वा वदामः, तत्र अस्माकं ये खलु गुरुपादाः हरेकृष्ण सद्पति महोदयाः इदानीमेव प्रतिपादितवन्तः यत् नैकैः पुरस्कारैः सम्मानिताः। इदानीमेव साक्षात् एतैः तत्र मानवी इति यद् बालोपन्यासः वर्तते, तद् उपन्यासम् अवलम्ब्य बालसाहित्यसम्मानेन सम्मानिताः संस्कृतसाहित्य अस्माकं साहित्य अकादमी पक्षतः। अपि च एतैः संस्कृत कवियों के व्यक्तित्व का विकास इति ग्रंथम् अवलम्ब्य उत्तर प्रदेश संस्कृत अकादम्या तत्र 1976 ईस्वीये संवत्सरे समाहिताः। तत्र 1978 ईस्वीये अखिल भारतीय प्राच्य विद्या प्रतिष्ठानेन तत्र पुरस्कृतः। अपि च 1979 ईस्वीये वाल्मीकि विमर्श इति शीर्षकम् अवलम्ब्य संस्कृत अकादमी पुरस्कारेण सम्मानितः। 1982 ईस्वीये संवत्सरे कुन्दमाला इति संस्कृत नाटकस्य अनुवादम् अवलम्ब्य मध्यप्रदेश संस्कृत परिषद पक्षतः राजशेखर पुरस्कारः लब्धः। 87 इति ईस्वीये भरतक द्वात्रिंशकात् अवलम्ब्य मध्यप्रदेश संस्कृत अकादम्या व्यास पुरस्कारेण सम्मानितः। अपि च बहवः सम्मानः तत्र सम्प्राप्ताः, परन्तु प्रमुखरूपेण तत्सर्वं कथयितुं न शक्यते। तथापि तत्र 1994 94-एकविंशतितम ईस्वीये संवत्सरे सन्धानम् इति यत् एतेषां काव्यसङ्ग्रहः वर्तते, तदवलम्ब्य साहित्य अकादमी द्वारेण भारत सर्वकारस्य सर्वोच्च पुरस्कारः लब्धः। यदैः आचार्यपदैः इदानीमपि सम्मानाः प्राप्यन्ते, तेषां सर्वेषां सम्मानानां अत्र प्रतिपादनं सर्वथा कर्तुं नैव शक्यते। पदे एतावत् कथयितुं शक्यते यत् एतेषां व्यक्तित्वम् अतीव दुष्करं वर्तते वा व्यक्तित्वं ज्ञातुं सर्वथा दुष्करं वर्तते। यतोहि एते न केवलं परिवारस्य वा विद्यार्थिनां वा तेषाम् उपरि चिन्तनम् एतेषां वर्तते, अपि च समग्रस्य समाजस्य कृते तेषां चिन्तनं वर्तते। तत्र नासौ किमपि कस्मादपि विभेति स्वयमेव सन्धानमिति स्वकीय मौलिक काव्यसङ्ग्रहः वर्तते, तस्य प्रस्तावनायाम् असौ निर्भीकरूपेण उद्घोषयति, स्पष्टम् आवेदयति। तस्य निर्भीकत्वं पश्यन्तु भवन्तः। ते कथयन्ति, यदि नो शृणुते कश्चित् यदि नैव पठत्यपि तेन मे किमिह छिन्नं विच्छिन्नं विकलभवे।
एतादृशं व्यक्तित्वं वर्तते। तेषां चिन्ता नास्ति कोऽपि तस्य काव्यं पठेत् वा शृणुयात् वा पठित्वा श्रुत्वा वा किमपि वदेत् इति न जानीमः। अहं जानामि एकदा तत्र काशी राष्ट्रीय संघस्य आसीत् सागर विश्वविद्यालये यदा एते विभागाध्यक्षाः आसन् तदानीम् अभिराज राजेन्द्र ऋषि महोदयाः तत्र मुख्यातिथित्वेन तत्र समागताः सन् तत्र राष्ट्रीय संघस्याम्। अपि च तत्रैव तदनन्तर श्रीवास्तव इति कश्चन कुलपतिः आसीत्, स अध्यक्षं कुर्वन् आसीत् तस्य कार्यक्रमस्य वा तस्य संघस्याः। तत्र दशनिमेषः विलम्बेन एव कुलपतयः समागताः। तदानीम् आचार्यवर्याः ये खलु तेषाम् अधीने एव कार्यं कुर्वाणाः आसन्, परन्तु यदा कुलपतयः आगताः ते उक्तवन्तः किं भवान् भवेयुः नाम अस्य विश्वविद्यालयस्य कुलपतयः, परन्तु अस्माकं ये खलु सारस्वतः अतिथयः सारस्वत विद्वांसः आगताः यथा अभिराज राजेन्द्र ऋषि महोदयाः, ते अत्र आगत्य अत्र वर्तन्ते, परन्तु भवान् अत्र आगच्छति विलम्बेन, एतत् शोभनीयं न भवति, एतद् भवतां कृते अशोभनीयं वर्तते। भवन्तः अस्माकं सारस्वतविदुषः न तथा गरिमत्वं प्राप्नुवन्ति। तत्र कुलपतिभिः तत्र क्षमायाचनापि कृता। एतादृशं वैदिकं व्यक्तित्वं वर्तते अस्माकं अभिनव आचार्यस्य राधावल्लभस्य। आचार्य राधावल्लभस्य रचनासंसारस्तु विशालः वर्तते। 200 अधिकं रचनाः इदानीं सञ्जाताः। प्रायशः धाराप्रवाहेण एते रचयन्तः सन्ति। एते तु रचयन्ति बहुविध शाखासु, यथा अस्माकं सत्पति महोदयैः उक्तं यत् काव्येषु महाकाव्येषु गीतिकाव्येषु मुक्तकाव्येषु यथा प्रवृत्ति वर्तते तथा नाट्यशास्त्रे प्रवृत्ति वर्तते। तत्र समीक्षाग्रन्थेषु अपि अनित्यग्रन्थेषु अपि वर्तते एव। इदानीं पश्यन्तु, तत्र ये खलु यूट्यूब् पश्यन्ति, ये खलु ये संयोजिताः सन्ति गुरुपादेशः वा अन्यत्र विमर्श इत्यादिषु बहु वाट्सप् समूहाः बहवः सन्ति। तेषु एतेषां नास्ति किमपि एतादृशं दिनं वा एतादृशः दिवसः यत्र तेषां व्याख्यानं न भवेत्। तत्र नाट्यशास्त्रम् अवलम्ब्य भवतु वा तत्र आधुनिकसंस्कृतसाहित्यम् अवलम्ब्य भवतु, विषयं भवतु वा तत्र शोधकार्यं शोधपरम्परां भवतु, भारतीयज्ञानपरम्पराम् आदाय भवतु वा रामायणं भवतु आदाय भवतु, महाभारतम् अवलम्ब्य भवतु, नवीनप्रकाशनम् अवलम्ब्य भवतु, एतेषां रामकथाम् अवलम्ब्य वा भवतु, तत्र एतेषां व्याख्यानं नैरन्तर्येण एव प्रचलत् वर्तते। तत् किं वा अधिकं वदामि। यदा इति षड्वर्षात्मकः बालः आसन् तदानीमेव एतैः काव्यरचना प्रारब्धा। अहं मन्ये साक्षात् सरस्वती एव वाग्देवी एव एतेषां जिह्वायां वर्तते। मया अनुभूतमपि यदा उत्तरयानेन एते चालयन्तः आसन्, अहं पृष्ठतः विद्यार्थित्वेन एतेषां पृष्ठभागे उपविष्टः आसम्। एते तदानीमपि काव्यं तात्कालिकरूपेण रचयित्वा गायन्तः परिरक्षन्ते स्म। इदानीं मम अनुभूतिः वर्तते एव। अस्तु, तावत् एतैः आचार्यैः 200 अधिकानि पुस्तकानि रचितानि, मौलिकानि भवन्तु वा अनुदितानि भवन्तु वा सम्पादितानि भवन्तु सन्ति। तासां रचनानां वा तासां कृतीनां कश्चन विभागत्वेन विभाजयितुं शक्येत, वर्गत्वेन वर्गीकरणं कर्तुं शक्येत। तदा मौलिकसंस्कृतरचना यदि रचनाः पश्यामः तर्हि एतेषां 20 मौलिकसंस्कृतरचनाः वर्तन्ते। तत्र संस्कृतभाषायां यथा संस्कृतभाषया वा संस्कृतभाषा साहित्यसंरचने यथा एतेषां प्रवृत्तिः वा गतिः वर्तते, तथैव हिन्दी भाषायां वर्तते। आङ्ग्लभाषामाध्यमेन अपि समीक्षा इत्यादिकं कार्यं कुर्वन्तः परिलक्ष्यन्ते। मौलिकसंस्कृतरचना एतेषां सन्ति 30 प्रायः रचनाः। तत्र मौलिक अध्ययनात्मकरचनाः अनुसन्धानात्मकरचनाः वर्तन्ते 40 संख्यकाः प्रायशः।
यतोहि इदानीमपि ते रचयन्ति सर्वं तु ज्ञातुं न शक्यते मया पूर्वमेव उक्तं यथा असितगिरिसंसार तज्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी तत्तमुर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदवित्तगुणानां ईशपारं न जाति तादृश एव एषः आचार्य वर्तते साक्षात् सैव वर्तते अहं शिवस्य अवतारत्वेन एतान् आचार्यान् अहम् अनुभवामि अपि च एतेषां वर्तते सम्पादिताः ये खलु रचनाः याः रचनाः सन्ति ताः प्रायः 20 वर्तन्ते अपि च विशिष्टाध्ययन परियोजना इत्युक्ते तत्र रिसर्च् प्रोजेक्ट् इत्यादि प्रतिवेदनात्मकरचनाः सन्ति तेपि 15 ताः वर्तन्ते अभिनन्दनसङ्कलात्मक रचनाः सम्पादिताः अभिनन्दनग्रन्थादिकाः सन्ति तेपि 10 प्रायः सन्ति संस्कृतग्रन्थानां समीक्षा सम्पादनात्मकरचनाः अपि एतेषां प्रायशः 30 वर्तन्ते भाषान्तररचितग्रन्थानां संस्कृतानुवादात्मकरचनाः प्रायशः 10 वर्तन्ते अनुदिताः रूपान्तरितरचनाः प्रायशः 30 वर्तन्ते मौलिकहिन्दीरचनाः प्रायशः 10 वर्तन्ते एवं भूतः साकल्येन 200 रचनाः स्युः मौलिकसंस्कृतरचनानां सामान्यपरिचयः तु नितान्तम् अपेक्षते इति तत्र मौलिकसंस्कृतरचनाः काश्चन मया सङ्गृहीताः तासां रचनानाम् उपरि अत्र केवलं नामगणनदृष्ट्या नामगणनं क्रियते संस्कृत नाट्यरचना यथा वर्तन्ते तासु नाट्यरचनासु एवं प्रेमपीयूषं चण्डूलप्रस्थीयं नाट्यमण्डपं भारतीय रङ्गसमुन्मेषः प्रेक्षणकसप्तकं सुशीलाप्रेक्षणकम् इत्यादिकं वर्तन्ते इत्यादि रचनाः वर्तन्ते नाट्यरचनात्वेन संस्कृतगद्यरचनात्वेन तथा महाकविकण्टका संस्कृतनिबन्धकलिका आदिकविर्वाल्मीकिः उपाख्यानमालिका विक्रमचरितम् अभिनवसुखसारिका तत्र थाईदेशस्य इतिहाससंस्कृतिश्च अन्यच्च स्मितरेखा आत्मानात्मनम् अनुभवविधि ताण्डवम् अपि च तत्र इदानीम् एव तत्र यस्य कृते ते एतैः बाल साहित्य अकादमी पक्षतः तत्र सम्मानितः एते एवति बालोपन्यासः मानवी इति उपन्यासः वर्तते संस्कृतगद्यरचना संस्कृतपद्यरचना इति कथयितुं शक्यते सद्य पद्यरचनानां तत्र एवं शीर्षकाणि भवन्ति सन्धानं लहरिदशकं गीतधिवरं सम्प्लवः संसरणं समष्टिः इदानीमेव तत्र सद्यः वर्षद्वयाभ्यन्तरे वा वर्षत्रयाभ्यन्तरे प्रकाशितं महाकाव्यद्वयं वर्तते एकं वर्तते कविचरितं पूर्वं नाम आसीत् वाल्मीकिचरितमिति कालान्तरे एतैः आचार्यपादैः कविचरितमिति तस्य नामकरणं कृतम् इति प्रकाशनाधीनं वर्तते वाल्मीकिचरितं प्रकाशितं सम्पूर्ण इदानीं यावत् प्रकाशितं न वर्तते प्रकाशनाधीनं वर्तते कविचरितम् अपि च सौभाग्यनुपुरम् इति सद्यः एव प्रकाशितं वर्तते तेषां महाकाव्यं वर्तते काव्यशास्त्रीयरचनात्वेन एतेषां वर्तते अभिनव काव्यालङ्कारसूत्रम् अतीव सुन्दरं रमणीयतमं वर्तते तद् पश्यामः तत्र कीदृशी एतेषां शोधदृष्टिः वर्तते तद् कालान्तरे पश्यामः एवमेव हिन्दीभाषायामपि बहुरचनाः सन्ति तेषाम् अत्र परिगणनं कर्तुं नैव शक्यते यतोहि अत्यल्पेन कालेन कथं वा प्रकाशितुं शक्यते यतोहि बहु किमपि अस्माभिः इदानीं वक्तव्यं वर्तते सम्पादितकार्याणि अपि बहूनि सन्ति अनुदितकार्याणि सन्ति तेषां सर्वं विवरणमत्र उपपादयितुं प्रतिपादयितुं नैव शक्येत इति कृत्वा किञ्चित् अग्रे सरामः तत्र आचार्य वर्याणां यत् शोधकार्यपरम्परा वर्तते वा गवेषणाधारा वर्तते तदुपरि अस्माभिः चिन्तनीयं किमपि कथनीयं भवति यतोहि आचार्य वर्याणां तत्र मार्गनिर्देशनेन तत्र संस्कृतविभागे 38
शोधार्थिनः शोधो कार्यं कृत्वा शोधोपाधिं विगम्य तत्र उपकृताः सन्ति। अष्ट अष्टात्रिंशत् शोधार्थिनः तत्र पश्यन्तु एतादृशी शोधदृष्टिः वर्तते आचार्याणां राधावल्लभ त्रिपाठिवर्याणां। तत्र सर्वेषां शोधप्रबन्धानां सर्वेषां शोधार्थीनाम् अत्र नामग्रहणं ग्रहीतुं नैव शक्यते, तथापि केषाञ्चिदेव तत्र अत्र परिगणनं कर्तुं शक्यते। यतोहि पश्यन्तु बहुमुखी प्रातिनिध्यं कथम् एतेषां शोधकार्ये वर्तते। यतोहि तत्र महाकाव्यं भवतु वा काव्यशास्त्रं भवतु, रामायणं भवतु, महाभारतं भवतु, रागकाव्यं भवतु, तत्र दर्शनशास्त्रं भवतु, तत्र बहुविधासु एतेषां प्रवृत्तिः आसीत् इति ज्ञातुं शक्यते। यथा संस्कृतरूपकोमि प्रकरण का विकास एकं शीर्षकं वर्तते, तदुपरि अपि शोधकार्यं जातम्। एतेषां मार्गनिर्देशनेन संस्कृतरूपकोमि प्रयोगधर्मिता, रागकाव्यपरम्परा, हरिवंशपुराणम् इति अवलम्ब्य तत्रापि वर्तते। संस्कृतशतकाव्यपरम्परा तदुपरि अपि तत्र शोधकार्यं कृतम्। एतेषां मार्गनिर्देशनेन साहित्यरत्नाकरस्य समीक्षात्मक अध्ययनमिति आचार्येण भागीरथीनन्द महोदयेन तत्र शोधकार्यं कृतं। चक्रपाणिविजयमहाकाव्यस्य समीक्षात्मक अध्ययनं, संस्कृत सुप्रभा नाम संस्कृत टीका सहित सम्पादनमिति एतत् महाकाव्यं यत् वर्तते, केवलं महाकाव्यं तत्र वर्तते, तत्र सम्पादनं संस्कृत टीका विधाय तत्र समीक्षणं विहितं। तत्र अहमेव तत्र शोधार्थी आसम्। तत्र भारतवर्षे प्रथमवारमेव तत्र संस्कृत टीकां विधाय शोधकार्यम् अस्माकं भारतवर्षे कृतम् इति तत्र प्रमाणं वर्तते। यतोहि परीक्षकाः ये आगताः तेऽपि तत्र चमत्कृताः सञ्जाताः। संस्कृतटीकाम् आदाय कथं वा शोधकार्यं कर्तुं शक्यते इति प्रश्नः आसीत्। यतोहि तत्र यथा मौखिकपरीक्षा आसीत् तदानीम् आचार्यत्रिपाठिभिः उक्तं यत् न यदा तत्र समीपे तत्र परीक्षकैः उक्तं, दिल्ली विश्वविद्यालयस्य सत्पाल नारंग महोदय आसन्, ते उक्तवन्तः यत् कथम् एवं भवति, संस्कृतटीकां लिखित्वा कथं शोधकार्यं कर्तुं शक्यते, एतत् तु कदापि न जातं। तदा एतत् आचार्यैः राधावल्लभ त्रिपाठी महोदयैः उक्तं यत् न कृतं यत् तदेव शोधकार्यं भवति, इदानीं क्रियते। अतः संस्कृतटीकाम् अवलम्ब्य सा परम्परा तदानीं तरकालात् एव प्रारब्धा इति त्वं जानामि। तत्र बच्चूलाल अवस्थी महोदयानां यत् दार्शनिकानाम् आचार्याणाम् उपरि अपि तत्र व्यक्तित्वकथनम् अवलम्ब्य अपि तत्र शोधकार्यं कृतम् एतेषां निर्देशनेन। ऐतरेयब्राह्मणम् अवलम्ब्य अपि कृतम्। तत्र आयरन इन संस्कृत ड्रामा इति क्षेत्रवासी पंडा महोदयैः शोधकार्यं कृतम्। एवं स्मृतितत्त्वम् अवलम्ब्य अपि तत्र रमाकान्त पाण्डे महोदय आचार्यैः तैः अपि शोधकार्यं कृतम् एतेषां मार्गनिर्देशनेन। तत्र समुदायेन 38 शोधार्थिभिः शोधकार्यं कृतम् एतेषाम् आचार्यवर्याणां मार्गनिर्देशनेन। अपि च आचार्य राधावल्लभ त्रिपाठीनाम् उपरि इदानीमपि शोधकार्यं क्रियते। अपि च तेषां रचनासंसारमवलम्ब्य बहु किमपि शोधकार्यं कृतं। मम एव मार्गनिर्देशनेन तत्र एकेन शोधार्थिना तत्र 5 वर्षेभ्यः पूर्वमेव वा 10 वर्षेभ्यः पूर्वमेव तत्र संस्कृत साहित्य में प्रोफेसर राधावल्लभ त्रिपाठी के साहित्य में लोक चेतना इति विषयम् अवलम्ब्य तत्र शोधकार्यं विहितम्। तत्र तेषां प्रेक्षणिकसप्तकम् अवलम्ब्य अपि तत्र ग्वालियर विश्वविद्यालयतः काचित् शोधछात्र्या वा छात्रया तत्र शोधकार्यमपि कृतम्। अपि च आचार्य राधावल्लभ त्रिपाठी वर्याणां यद् गद्यकाव्यजातं वर्तते वा कथानकं वर्तते, कथासाहित्यं वर्तते, उपन्यासजातं वर्तते, तदवलम्ब्य अपि तत्र शोधकार्यं कृतमेव, तत्र शोधोपाधि प्राप्तः। इदानीमेव प्रत्यग्नमेव यत् प्रकाशितं वर्तते तत्र सौभाग्यानुपुरम्, अपि च इदानीमेव रचितं वर्तते कविचरितं। तदुपरि अपि इदानीं मम मार्गनिर्देशनेन तत्र शोधार्थिभिः शोधकार्यं क्रियते। तत्र एकः सहआचार्यः वर्तते, तस्य नाम वर्तते ब्रजेश शास्त्री।
सः इदानीं शोधकार्यं कुर्वन् अस्ति। कविचरितमिति महाकाव्यम् अवलम्ब्य। अपि च एकः सः आचार्य सहायक आचार्य वर्तते मेघा इति। सा अपि सौभाग्यानुपुरम् इति यत् महाकाव्यं वर्तते तस्य महाकाव्यस्य समीक्षात्मक अध्ययनम् इति विषयम् अवलम्ब्य सा अपि शोधकार्यं कुर्वती अस्ति। अपि च मानवी इति बालोपन्यासः वर्तते तस्य उपन्यासस्य समीक्षात्मक अध्ययनम् इति विषयम् अवलम्ब्य कुलदीप सिंह वर्तते सति शोधकार्यं कुर्वन् अस्ति इति। इदानीमपि राधावल्लभ त्रिपाठी वर्याणां उपरि शोधकार्यं नैरन्तर्येण क्रियते। एतादृशः विद्वान् वर्तते आचार्य वर्तते। एतेषां गवेषणादृष्टिः वर्तते आचार्यवर्याणां। तेषाम् आचार्यवर्याणां यत् साहित्यं वर्तते तस्य शोध प्रातिभ्यं यथा स्वयस्य वर्तते तथैव आचार्यवर्यस्य याः रचनाः वर्तन्ते याः कृतयः वर्तन्ते तासु कृतिषु तत्र शोधकार्य से नवीना दृष्टयः बहवः सन्ति। प्रमुखरूपेण अर्वाचीन संस्कृत साहित्यस्य यत् उद्देश्यं वर्तते वा यत् क्षेत्रं वर्तते तद्भवति सामाजिक चैतन्यं वा सामाजिक अवबोधनं। तदेव आचार्यवर्याणां प्रमुखम् उद्देश्यं। तदवलम्ब्य शोधकार्यं प्राचुर्येण कर्तुं शक्यते। ततोहि स्वयमेव आचार्यः राधावल्लभः लहरी दशकम् इति यद् गीतिकाव्यं वर्तते तत्र जनता लहरी वर्तते। जनता लहर्याम् एकं पद्यं वर्तते तदेव तदत्र अहं प्रतिपादयामि। ततः विवेचयितुं शक्यते यत् कथं लोकचैतन्यं वा तत्र जनता जनकवित्वं तस्य वर्तते वा जनवादित्वं वर्तते वा लोकचेतनायाः आवश्यकता कथं वर्तते ज्ञातुं शक्यते। स कथयति यदि लोकचैतन्यं नास्ति लोकचैतन्यस्य यदि अभावः वर्तते तर्हि शास्त्रस्य वा शास्त्राणां धर्माणां समस्त पौराणिकवृत्तानामपि निरर्थकत्वम् इति। तदिदं पद्यं वर्तते। कथयति शास्त्रस्य अध्ययनं वृथाधिकतरं धर्मस्य चर्चा वृथा वैकल्यं कृता कथापि सकला पौराणिकी शाश्वती नोद्याता जनता जनस्य हृदये नारायण संस्थित नोज्ञाता यदि नु कृतस्ति जनतो तद्वधाय यत्नो नवा। पश्यन्तु एतादृशं यत् लोकचैतन्यं प्रमुखम् उद्देश्यं वर्तते आचार्य राधावल्लभीय रचनानां। तदिदं लोकचैतन्यं तदा इदानीं यत् खलु उपादेयत्वं वर्तते अस्माकं भारतीय समाजस्य कृते। यतोहि कस्यचित् अपि समाजस्य यदि संवर्धनम् अपेक्षते राष्ट्रस्य संवर्धनम् अपेक्षते तर्हि तस्य समाजस्य यत् मानविकं मानविक जीवनमूल्यबोध वर्तते मानविक जीवनमूल्यबोधस्य संवर्धनं नितान्तम् अपेक्षते। तत्र इदानीं मानवीय जीवनमूल्यबोधस्य यथा ह्रासः भवति तथा ह्रासः कदाचित् अपि नैव सञ्जातः। अतः इदानीन्तन समाजे अस्य मानवीय अपहृत मानवीय जीवनमूल्यबोधस्य पुनः संवर्धनं नितान्तम् अपेक्षते। तद्दृष्ट्या एव आचार्य राधावल्लभीय या कृतयः वर्तन्ते रचनाः वर्तन्ते तासां रचनानाम् उपादेयत्वं वर्तते। तत्र प्रमुखरूपेण यदि पश्यामः यत् खलु सांस्कृतिकपर्यावरणचेतना दृष्ट्या भवतु वा तत्र प्राकृतिकपर्यावरणदृष्ट्या भवतु इदानीं तदेव वैशिष्ट्यं वर्तते। यतोहि सांस्कृतिकपर्यावरणप्रदूषणम् इत्युक्ते सामाजिकविसङ्गतिः इति नाम संक्षिप्तं निर्वचनं। तत्र पुनः सामाजिकविसङ्गतौ किं भवति न दलितपीडा दुर्बलसोपरि
सबलस्य अत्याचारः, क्षणिकदुर्दशा, नारीनिर्यातना, भ्रष्टाचारः, उत्कोचग्रहणं, व्यभिचारः, दुराचारः, अनीतिः, कुरीतिः, धर्माडंबरता, आतंकवाद, अशिक्षा, संस्कारहीनता, झनोल्लुपता, स्वार्थप्रधानता इत्यादि उच्छृंखलता इत्यादीनि तत्त्वानि अधिकुर्वन्ति। सांस्कृतिकपर्यावरणस्य प्रदूषणत्वेन तदेतस्य तु उत्थानं वा अवबोधनं नितान्तम् अपेक्षते इति कृत्वा तत् दृष्ट्या वा इदानीं शोधकार्यं कर्तुं शक्यते इति आचार्य राधावल्लभस्य साहित्ये तत् परिलक्ष्यते। यथा वयं पश्यामः गीतधीवरमिति यत् गीतकाव्यं वर्तते आचार्य राधावल्लभ त्रिपाठी महोदयानां, तत्र कवि किं कथयति न तत्र तथाकथित प्रगतिवादेऽस्मिन् भौतिकवादे अत्याधुनिक युगे सामाजिकी या विसङ्गतिः वर्तते तां विसङ्गतिं दृष्ट्वा विशेषतया दुर्बलस्य उपरि सबलस्य यत् पराभवत्वं तद् दर्शनं नितरां दूयते कविवरस्य चेतः। तद्दृष्ट्या स कथयति तत् पद्यं वर्तते यथा त्रायते दुर्बलं मत्स्यं एनं लघुं द्रक्ष्यमाणं तु पिनेन मिनेन कः पश्यतो विप्लवं किं पाथुनिदो मानसी धीवरस्य यथा जयति। पश्यन्तु स कथयति धीवरः स्वकीयम् आत्मानं सह धीवरत्वेन विरुते। अपि च धीवरस्य पीडा भवति इत्युक्ते कविवरस्य तस्यैव आचार्य त्रिपाठी वर्यस्य चेतः सम्पीड्यते इति सः कथयति। अपि च एवम् अग्रे गत्वा सः कथयति यत् संसारे किं किं घटते, कः विसङ्गतः भवन्ति। तत्र पश्यन्तु यथा छात्राः भवन्ति, छात्राः इदानीं कथम् उच्छृङ्खलिताः भवन्ति। ते कथयन्ति यत् छात्राश्च भित्तिषु लिखन्ति निरर्गलानि वाक्यानि शिष्टजना वक्त्रदृश्योत्थितानि प्रशिक्षितानि तापं तदक्षरगतं किल भावयन्त्यः किञ्चित् भवन्ति सफला चतुला चिरन्त्यः। तत्र साम्प्रतिकस्मिन् नैतिकतायाः च ह्रासः भवति, एतावान् अधिकायते। येन भौतिकवाद विमोहिताः सन्तः कर्तव्याकर्तव्यविवेकरहिताः भूत्वा तत्र एते एवं कुर्वन्ति। अपि च भ्रष्टाचारः एतादृशः वर्धितः यत् कोऽपि तद्द्रष्टुं नैव शक्यते। तत्र पश्यन्तु ये खलु दरिद्राः भवन्ति, ये खलु इत्युक्ते दरिद्राः तु इति कथयितुं न शक्यते, ये खलु धनहीनाः भवन्ति तेषां कीदृशी दशा वर्तते। रोटिकालहरी इति काव्यं वर्तते, रोटिकालहरी इति काव्यं वर्तते। तत्र कवि कथयति अर्ज्यते रोटिका क्यनचि स्वहि श्रमैः स्वेदधाराञ्चितैरुच्चसद्बाहुभिः खाद्यते निःश्रमं तुन्दिलषष्टिभिः गोर्गलिन् हेपयद्भि कुलाङ्गारकैः। केनचित् प्रावुतैः प्राप्यते रोटिका केनचित् वोत्कचमादाय सा प्राप्यते अग्रहस्तं पुरा सारयित्वा दिने दिने स्वैरैः केनचित् दीक्ष्यते। पश्यन्तु तत्र बहवः ये खलु धनहीनाः वर्तन्ते ते वा श्रमिकाः भवन्ति, ते रोटिकायाः अर्जनं कीदृशा महता श्रमेणैव कुर्वन्ति। परन्तु ये खलु धूर्ताः प्रवञ्चकाः सन्ति, श्रेष्ठिनः राजनीतिकाः राजनीतिकाः सन्ति, राजनीतिपुरुषाः सन्ति, ते तु बहु अन्यायमार्गेण ते स्वकीयम् उदरं पूरयन्ति इति महती व्यथा वर्तते कविवराम्। अतः स कथयति बुभुक्षितः करोत्यैव पापानि इति दशो वृथा उदरं भरः किं किं पापमत्र न कुर्वते। कीदृशं यथार्थं सत्यं स वदति। जनाः कथयन्ति यद् बुभुक्षितः किं न करोति पापम् इति उक्ति वर्तते, प्रसिद्धा उक्ति वर्तते। परन्तु इदानीं सा उक्तिः आचार्य त्रिपाठीवर्याणां चिन्तनेन अपास्तः। यतो एते कथयन्ति बुभुक्षितः पापं न करोति, परन्तु यः खलु उदरं परिवर्तते यस्य उदरं पूर्यते पूरितहृदयः वर्तते यः स एव पापं कुरुते। यस्य अधिकं धनं वर्तते सः कथयति अपरम् अधिकम् इष्यते, अधिकं भवतु इति एतादृशी तत्र किं भवति न परस्परं ततसं यः खलु स्पर्धा वर्तते यः तया स्पर्धया इदानीं समाजस्य अपतनं भवति। एतत् सर्वं पश्यन् एव तत्र आचार्य राधावल्लभ त्रिपाठी स्वकीयस्य अन्तःकरणे
बारं कष्टम् अनुभवति इति एतत् चिन्तनं वर्तते तस्यां तस्य रचनासु। अपि च तत्र न केवलं संस्कृत काव्येषु अपि तु तत्र यत् खलु आचार्य राधावल्लभ त्रिपाठिवर्याणां यत् नाट्यसाहित्यं वर्तते अपि च गद्यसाहित्यं वर्तते तत्रापि यत् लोकचैतन्यं वर्तते सांस्कृतिकं पर्यावरणस्य अवतनं वर्तते तद् द्रष्टुमपि शक्यते। प्रचुरमात्रेण सः एतत् सर्वं प्रतिपादयति। यथा तत्र एतेषां वर्तते यत् गद्यसाहित्यं तत्र अभिनवसुखसारिका वर्तते, तत्र उपाख्यानमाला वर्तते, अपि च तत्र मानवीति उपन्यासः वर्तते, तत्र सर्वत्र विक्रमसरितं वर्तते, अन्यच्च वर्तते, तत्र प्रचुरं तत्र एषा सामाजिकविसङ्गतिः द्रष्टुं शक्यते। वस्तुतः तत्र एतेषां यत् मायावीन उपाख्यानम् इति एकं उपाख्यानं वर्तते, तत्र साम्प्रतिकजनाः कथं तथाकथित प्रगतिवादस्य नाम भौतिकवादस्य मायया व्यामोहिताः सन्तः स्वकीयां संस्कृतिं सांस्कृतिकनिधिभूतां नदीमातृकां तन्महत्तां च विस्मृत्य मृगमरीचिकाम् अनुधावन्ति इति तथ्यं प्रतीकात्मकत्वेन काल्पनिकपात्रचरित्रैः कविना उपस्थापयितं तदपि द्रष्टुं शक्यते। तत्र कविरत्र यदापि कमपि उत्सुङ्कलं युवानं मालिनद्याः सत्ताम् अवलम्ब्य प्रश्नं पृच्छति तदा तु युवा तत् प्रत्युत्तरयति तत्र सांस्कृतिक पर्यावरण प्रदूषणस्य छाया कविश्चेत पीडयति स्पष्टं परिलक्ष्यते। तद्यथा स कथयति स तु उपेक्षया क्षणं निभाल्य तत्र गद्यांशः वर्तते सः तत्र खलु एतद् दर्शनं परिलक्ष्यते। स तु उपेक्षया क्षणं निभाल्य यः प्रश्नं करोति मायी नदी कथं वर्तते या कीदृशं रूपं वर्तते सा कथयति स तु उपेक्षया क्षणं निभाल्य माम् उद्दीयमानदशा प्राह नदी का नाम नदी केयं मालिनी वा न जानामि मालिनी किमुक्तामपि माधुरीं जानामि वा श्रीदेवीं वा। पश्यन्तु एतादृशी वर्तते दृष्टिः आचार्यवर्याणां। तव अभिनवशाकुन्तलं वर्तते इति अन्यदुपाख्यानं तत्रापि स इदानीं यत् नारी दशा वर्तते तदपि चिन्तयित्वा तदपि तत् कथं पीडामनुभवति कवि तत् परिलक्षयितुं शक्यते। कवि कथयति नारी साहचर्यं पुरुषजीवनस्य अभिन्नाङ्गत्वेन अपि पुरुषस्य भाग्यपरिवर्तनोपायभूतमिति यत् तदेव जीवनदर्शनं तदेव परिलक्षयितुं शक्यते। तर्हि यथा कथयति असौ राजा लम्पट कामुक सठश्च वर्तते अत्र अभिनवशाकुन्तले स कथयति अभिनवशाकुन्तलम् इति तत्र वर्तते आचार्य राधावल्लभस्य इति वर्तते तत्र कथयति असौ राजा लम्पट कामुक सठश्च वर्तते न सख्य शकुन्तलां तां बलाचिकित्सति प्रत्यक्ष दृष्टमपि वृत्तमेतत् कस्मैर् वीर्याणि ये राक्षकः ते भक्षकः जातः इति इदानीन्तनः समाजः अतीव व्यभिचारग्रस्तः इति। तत्र नाट्यसाहित्येपि पश्यन्तु तत्र प्रेक्षणिकसप्तं वर्तते तत्र मुक्तिः इति एकं लघुनाटकं वा प्रेक्षणिकं वर्तते। तत्र कवि कथयति मुक्ति केनापि तत्र यथा अस्माकं चिन्तनं वर्तते दर्शनशास्त्रेषु वर्तते कि मुक्ति भवति यदा शरीरस्य त्यागः भवति वा कथं भवति तत्र बहवः एवं चिन्तयति। तत्र दर्शनेषु तत्र बहु किमपि प्रतिपादितं वर्तते कदाचित् पदार्थानुसन्धिज्ञानेन मुक्तिः भवति इति दर्शनं भवति कदाचित् वेदान्तशास्त्रे अधीतदर्शनं भवति यत् ब्रह्मसाक्षात्कारेण भवति कश्चित् चिन्तयति मृत्योः अनन्तरं भवति एवं मुक्तिः चिन्तनं। परन्तु आचार्य राधावल्लभ त्रिपाठी कथयति यद् मुक्तिः भवति तत्तु इदानीन्तन यत् कर्तव्यकर्म भवति तस्य सम्पादनेन मुक्तिः भवति। एतदवलम्ब्य स मुक्ति इति यत् नाटकं वर्तते तस्य यः नायकः वर्तते स नायकः यदा तत्र दानं करोति बहवः आगच्छन्ति तत्र किमपि वर्तते न शुल्कम् आदातुं नायकात्
यत् नाट्यकार कस्य रङ्गमञ्चे कथयति कि अहं नाट्यं सम्पादयामि, कस्य राजनेता आयाति कि अहं तत्र शुल्कं ददातु, अन्येपि सामाजिकाः यन्ति याचन्ति, परन्तु सः सूत्रधारः यः नायकभूतः वर्तते सः न ददाति। परन्तु कदाचित् तदानीम् एकः बालः, लघुबालः आयाति, सः लघुबालः आगत्य तत्र किं करोति, न सः कथयति किञ्चित् रूप्यकं देहि, अहं कार्यं करोमि, अतः एकं रूप्यकं देहि। तदानीं पात्र यः सूत्रधारः वर्तते यदा गच्छति तस्य पदत्राणं वर्तते, पदत्राणस्य तत्र परिष्करणं करोति सः बालः। तदानीं पुनः तस्य शृङ्खलयाः हस्तबद्धः भवति तस्य सूत्रधारस्य। तदानीं सः किं करोति, सः कथयति मम हस्तः पदबन्धितः वर्तते, अहं दातुं न शक्नोमि, भवान् यदा पदत्राणस्य कार्यं समापयति तदा मम कोषात् आदाय गच्छति। तदानीं कथयति सः बालः कोषात् सूत्रधारस्य कोषादेव एकं रूप्यकं स्वीकरोति। तदानीं तस्य शृङ्खला किं भवति, शृङ्खलाबन्धनस्य विच्छेदः भवति, शृङ्खला रहितः भवति सः सूत्रधार नायकः इति नाटकस्य। तस्य प्रतिबिम्बत्वेन आचार्यः कथयति कि मुक्तिः किं भवति, न अत्र सत्पात्रे दीयते दानम्, अपि च एषः कर्तव्यकर्म करोति, एषः बालः कर्तव्यकर्म कृत्वा परिश्रमेण एकं रूप्यकम् अर्जितम्, अतः मया तस्मै यत् द्रव्यं प्रदत्तम् एतेन मुक्तिः सञ्जाता, न तु तत्र ये सामाजिकाः आयन्ति तत्र मन्दिरस्य स्थापनां कुर्वन्ति, ते दानं याचन्ति, किमपि कुर्वन्ति, तत्र राजनेताः आयन्ति शुल्कं याचन्ति, तत्र दानेन भवति। सत्पात्रे दीयते दानं यदि तथ्यं वर्तते तदेव मुक्तिः भवति। एव एतादृशं नाटकं लिखति वा एतादृशं काव्यं रचयति आचार्य राघव त्रिपाठी। एतत् वैशिष्ट्यं वर्तते आचार्य राघवस्य। चरेव मुक्तितत्त्वम् अवलम्ब्य एव सः यदा आचार्य राघव त्रिपाठी तत् अभिनव काव्यालङ्कसूत्रवती इति काव्यं लिखितं, तत्र काव्यस्य यत् प्रयोजनं वर्तते, किं कथयति, मुक्तिः तस्य प्रयोजनं किं वदति, तत्र लिखतु काव्यस्य स्वरूपं भवति लोकानुकीर्तनं काव्यम्, अपि च मुक्तिः तस्य प्रयोजनम्। एतत् चिन्तनीयम्, एतत् दृष्ट्या एव शोधकार्यं कर्तुं शक्यते। यतोहि अस्माकम् आचार्य यदा काव्यस्य यत् स्वरूपं वर्तते तदा शब्दार्थो सहितो काव्यमिति भावेन उक्तं, तत्र अग्रे गत्वा आचार्याः सर्वे प्रायस्य तदेव अनुसरन्ति। आचार्य मम्मटको तदवसु शब्दार्थो सगुणाभरणं प्रति पुनः क्वापि काव्यं वा रमणीयर्थप्रतिपादितशब्दः काव्यं, वाक्यं रसात्मकं काव्यं विश्वनाथकविराज कथयति भवति, तत्र शब्दार्थो सहितो काव्यम् इति वा शब्दार्थयोः यत् तादात्म्यसम्बन्धः तदेव काव्यं भवति। परन्तु नवीनदृष्ट्या तत्र आचार्य राघवल्लभ कथयति न किं भवति, न लोकानुकीर्तनं काव्यं, यतोहि लोकस्य अनुकीर्तनं काव्यं, तत्र शब्दार्थो एव साहित्यं वर्तते एव, परन्तु प्रमुखरूपेण लोकानुकीर्तनं काव्यं यत् कथयति, लोकानुकीर्तनकाव्ये कथनेन कि लोकस्य चैतन्यावगमनम् इति। यदि लोकं परित्यज्य एव किमपि न भवति, अतः लोकस्य एव ध्यानं, लोकस्य अवचेतनं यत् तदेव काव्यं भवति। अपि च काव्यस्य किं प्रयोजनं, मुक्तिः तस्य प्रयोजनम् इति कथयति। मुक्तिः इत्युक्ते भवतु नाम तत्र रससाक्षात्कार यथा साहित्यर्पणकार कथयति ब्रह्मास्वाद सुहृदरा, तदेव तु भवति किल। रसास्वादनं किं भवति, रसास्वादनम् इत्युक्ते रसस्य आस्वादनेन ब्रह्मसाक्षात्कारः, यथा ब्रह्मणः साक्षात्कारः भवति तथैव रसस्य आस्वादनेनापि साक्षात्कारः भवति, एतत् मुक्तिः भवति। तदेव रसस्य आस्वादनं कथं भवति, अत्र कथयति मुक्तिः तस्य प्रयोजनं। मुक्तिः इति कर्तव्यकर्म सम्पादनम् इति काव्यं भवति इति आचार्य राधावल्लभ त्रिपाठिनः प्रमुखं चिन्तनं वर्तते, दर्शनं वर्तते। एतत् दृष्ट्वा तत्र मानवी उपन्यासः भवतु वा सौभाग्यानुकूलं भवतु, तत्र वा कविचरितं भवतु वा तत्र अन्यः एको विक्रमचरितं भवतु, गद्यकाव्यं भवतु, तत्र सन्धानं भवतु, प्रेक्षणिकशास्त्रं भवतु, नाट्यशास्त्रं भवतु, तत्र सर्वत्र यथा मया चिन्तितं, यथा मया परिलक्षितं विमृष्टं, तत्र लोकचैतन्यमेव प्रमुखं प्रतिपाद्यं वर्तते आचार्यवरस्य कविवरस्य राधावल्लभ त्रिपाठिनः। एतद् दृष्ट्या एव तत्र चिन्तयित्वा एव तत् शोधकार्यं कर्तुं शक्यते। मन्ये तत्र समयः महान् सञ्जातः, तत्र अन्तिमे समये अहम् एतत् वदामि यत् ये खलु शोधार्थिनः सन्ति, शोधं कुर्वन्ति, ये खलु शोधं करिष्यन्ति,
तत्र इदमित्थं तया आचार्य राघवल्लभ त्रिपाठी वर्याणां याः रचनाः भवन्ति याः कृतयः भवन्ति तेषां तासां वा रचनानां सर्वासां तत्र शोधकार्यम् इदमित्थं तया सम्पन्नमिति कर्तुं न शक्यते। तत्र काव्ये हेतु भवतु वा काव्य स्वरूपं भवतु वा काव्य प्रयोजनं भवतु वा अलङ्कार चिन्तनं भवतु तद्दृष्ट्या काव्य शास्त्रदृष्ट्या भवतु वा यदि काव्यानि भवन्ति तत्र सर्वत्र शोधकार्यस्य नैकाः विधाः वर्तन्ते तासां विधानां उपरि शोधकार्यं कर्तुं शक्यते। नाहम् अधिकं वच्मि एतावदुक्त्वा अहं विरमामि। नमो नमः सर्वेभ्यः आयोजकेभ्यः मम प्रणामाञ्जलिः। अपि च सर्वे खलु श्रोतारः आगताः ये खलु गुरवः सन्ति तत्र यत्किमपि मया पत्रं पुष्पं तोयं फलम् इति न्यायेन यत्किमपि प्रतिपादितं तत् दाक्षिण्येन गुणेन क्षन्तव्योऽयं बालः कालस्तु बालस्यैव चपलः इति अहं विरमामि। नमो नमः धन्यवादः। धन्यवादाः आचार्याः। भवन्तः बहु सम्यक् अत्र आचार्याणां कृतिविषये आचार्याणां जीवनीविषये अत्र प्रतिपादितवन्तः। आधुनिककविषु सर्वश्रेष्ठोऽयं कविः राधावल्लभ त्रिपाठी। अभिनवकालिदासत्वेन वा अभिनवकालिदासरूपेण इमे परिचिताः। यथा भवन्तः उक्तवन्तः इमे आचार्याः मध्यप्रदेशे राजगढ़ इति स्थाने 1549 इति ख्रीष्टाब्दे जन्मग्रहणं कृतवन्तः। एषां पितृचरणाः अपि हिंदी भाषया अपि च संस्कृत भाषया महान् विद्वान् आसीत्। इमे आचार्याः सागर विश्वविद्यालयात् संस्कृत कवीनां व्यक्तित्वं विकासं च इति विषयम् आधारीकृत्य PhD इति उपाधिं प्राप्तवन्तः। पुनश्च प्राचीन भारते रंगमंच इति विषये डिलिट इति उपाधिमपि इमे प्राप्तवन्तः। पुनश्च इमे तत्र बहुषु तत्र देशेषु भ्रमणार्थं गतवन्तः। यथा शिल्पाकारन् विश्वविद्यालये बैंकॉक इति देशे तत्र गत्वा तत्र भाषणं दत्तवन्तः। कोलंबिया विश्वविद्यालयस्य न्यूयॉर्क विश्वविद्यालये अपि इमे संस्कृत अतिथि अध्यापकत्वेन अतिथि आचार्यत्वेन इमे तत्र कार्यं कृतवन्तः। पुनश्च राष्ट्रीय संस्कृत संस्थान इत्यस्य कुलपतित्वेन अपि कार्यं कृतवन्तः। एतावत् पर्यन्तं यथा भवन्तः उक्तवन्तः तेषां तत्र बहुनि गद्यकाव्यानि पद्यकाव्यानि नाटकानि कथाः उपन्यासः पुनश्च उपन्यास संग्रह रागकाव्यानि अलङ्कारशास्त्राणि समीक्षात्मक काव्यानि शोधकाव्यानि अनुवाद काव्यानि एतेषां सन्ति। एतावत् पर्यन्तं प्राप्तेषु तथ्येषु वयं वक्तुं पारयाम 167 बुक्स एतेषां संस्कृत हिंदी अपि च आंग्ल भाषया ग्रन्थाः वर्तन्ते। पुनश्च 227 गवेषणाधर्मी प्रबन्धाः अपि एतेषां वर्तन्ते। येषु कृतिषु तत्र सन्धानं लहरीदशकं संप्लवः सन्ति। पुनश्च संस्कृत साहित्ये तत्र मौलिक उपन्यासः तत्र उपन्यासद्वयं वर्तते मौलिक उपन्यासद्वयं वर्तते। तत्र कथा संग्रहद्वयमपि वर्तते। पुनश्च 3 नाटकानि पूर्ण नाटकानि अपि वर्तन्ते। तेषु यथा भवन्तः उक्तवन्तः प्रेमपीयूषं प्रेक्षण सप्तकं नाट्यमण्डपं विक्रमचरितम् अनुभव सुखसारिका इत्यादीनि काव्यानि नाटकानि अपि प्रधानरूपेण परिगणितानि भवन्ति। पुनश्च दमयन्ती भुवनदीपः एतद् भवति नाटकं। पूर्वरंग पागल हाथी जो मिटती नहीं है ये काहिनी संग्रह हिंदी भाषायां अपि वर्तते। पुनश्च इमे बहवः माने बहुनि
संस्कृत काव्यानि हिंदी भाषया अनुवादं कृतवन्तः। तेषु वेदान्तसारः, कुमारसम्भवं, कुन्दमाला, वेणीसंहारः आदि ग्रन्थाः अन्यतमः। पुनश्च कामसूत्रम् इमे आङ्ग्लभाषया अपि अनुवादं कृतवन्तः। पुनश्च नवस्पन्द, आयाति, षोडशी, शुकसारिका आदि तत्र बहवः सम्पादितग्रन्थाः एतेषां वर्तन्ते। पुनश्च यथा भवन्तः तत्र धीवर गीतम् इत्यस्मात् तत्र काव्यात् भवान् उदाहरणत्वेन यथा अत्र उपस्थापितवन्तः कथम् उच्चश्रेणीयजनाः नीचश्रेणीयजनानाम् उपरि अत्याचारं कुर्वन्ति, तेषाम् उपरि प्राधान्यं प्रतिष्ठापयन्ति। अस्मिन् विषये एतेषां या महती चिन्ता वर्तते सा चिन्ता अवश्यं प्रशंसायोग्या वर्तते। पुनश्च अत्र इमे बहुनि तत्र पाण्डुलिपि संग्रह आदि विषये बहुनि कार्याणि कृतवन्तः। साहित्य अकादेमी पुरस्कारमपि प्राप्तवन्तः। पुनश्च एतेषां कविता आधुनिक कवितानां यदि वयं विभागं कुर्मः, कवितासु आधुनिककालः, रीतिकालः, भक्तिकालः, आदिकालः एवं प्रकारेण एतेषां कवितानामपि भागं वयं कर्तुं पारयामः। पुनश्च एतेषां यानि काव्यानि, नाटकानि सन्ति तेषाम् उपरि अस्माकं गवेषकाः अनायासेन कार्यं करिष्यन्ति यथा भवन्तः उक्तवन्तः। इति हेतोः भवतां कृते व्यासश्री परिवारपक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। भवन्तः अस्माकम् आमन्त्रणं स्वीकृत्य समयं दत्वा अस्माकं समेषां पुरतः राधावल्लभ त्रिपाठी महोदयानां कृतिः उपस्थापितवन्तः। इति हेतोः व्यासश्री परिवारपक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। अद्य अस्माभिः सह बहवः गवेषकाः, बहवः मार्गनिर्देशकाः, बहवः शोधछात्राः सन्ति। न केवलं शोधछात्राः, अत्र बहवः आचार्याः अपि अस्माभिः सह संयोजिताः सन्ति। तासु वा अस्माकं श्री ललिताराणी महोदयाः, तत्र धनञ्जय वासुदेव द्विवेदिनः, पुनश्च धनञ्जय भंज महोदयः, सुनेली देई महोदयः, गतिकृष्ण पाणिग्राही महोदयः, कुलदीप कुमार महोदयः, तत्र नारायणन नंबोदरी महोदयः, अस्माकं सांस्कृतिक एक्सप्रेस महोदयः सत्यनारायण आचार्य महोदयः अपि अस्माभिः सह संयोजिताः सन्ति। पुनश्च रायगंज विश्वविद्यालयस्य विभागीय प्रमुखाः अतनु आढ्य महोदयः अस्माभिः सह संयोजिताः सन्ति। अस्य कार्यक्रमस्य ये भवन्ति निदेशकाः उमाकान्त पंडा महोदयाः अपि अस्माभिः सह संयोजिताः सन्ति। अत्र उपस्थितेभ्यः सर्वेभ्यः व्यासश्री परिवारपक्षतः अहं साधुवादं कृतज्ञतां धन्यवादं च वितनोमि। अपि च अस्माकम् आगामिनि भानुवासरे कः कार्यक्रमः भविष्यति अस्मिन् विषये सूचनां दातुम् अहम् अनुरुन्धे अस्माकं समन्वयक महोदयान् आचार्यान् बुद्धेश्वर षडङ्गी महोदयान्। आचार्यः। धन्यवादाः प्रशान्त कुमार महला महोदयाः, पूर्णचंद्र उपाध्याय महोदयैः सम्यक्तया राधावल्लभ कृतिषु गवेषणाधारा इति विषय उपस्थापितः। आचार्याणां मौलिककृतिषु अपि गवेषणां कर्तुं शक्यते। ये तु बहु विषयान् उपस्थापितवन्तः। वस्तुतः इमे राधावल्लभ त्रिपाठी महोदयाः भवन्ति साहित्ये कम्युनिस्ट वादस्य प्रचारकः। कम्युनिस्ट वादस्य इत्यस्य अर्थः भवति यत् कुत्रचित् अपि जनानाम् उपरि यदि पीडनं भवति, उच्च-नीच-भेदभावः भवति, तर्हि तत्र तेषां दृष्टिः, अतः तेनैव क्रमेण तेषां कृतिषु गवेषणाधारां वयं परिचालयितुं शक्नुमः। केषुचित् स्थलेषु तेषां दिग्दर्शनम् अपि पूर्णचन्द्र उपाध्याय महोदयैः प्रदत्तं। पुनश्च अन्ये बहवः तथैव विषयाः सन्ति। एतदर्थं लोकानुकीर्तनं काव्यमिति काव्यलक्षणं तेन विधाय। लोकस्य यत् चरितं तस्यैव चरितस्य गानं। तत्र मुक्तिः मुक्तिपदेन संसार तापात् मुक्तिः
आनन्दलाभः अनेनैव प्रकारेण तस्य प्रयोजनमपि। अतः तस्य आचार्याणां राधावल्लभत्रिपाठी महोदयानां अभिनवकाव्यालङ्कारसूत्रमिति काव्यशास्त्रीग्रन्थः अस्ति, तत्रापि गवेषणं कर्तुं शक्यते। आगामि भानुवासरे अहं तु चिन्तयामि प्रायः सोमनाथ दास महोदयाः आगमिष्यन्ति। हेतु ये कुलपतयः सन्ति तिरुपत्याः कुलपतयः महामान्याः ये सर कृष्णमूर्ति महोदयाः, तेषां काव्यकृतिषु गवेषणाधारा इति विषयम् उदयित्वा पर्यालोचयिष्यन्ति। तदनन्तरं वयं तावत् पर्यालोचयामः यद् ये विशिष्टाः कवयः सन्ति विराजराजेन्द्रमिश्र महोदयाः, दिवंगताः अस्माकं परमप्रियः आचार्यः भाति में भारतम् इत्यस्य रचयितारः रमाकान्त शुक्ल महोदयः, देवाप्रसाद द्विवेदी महोदयः, बहवः आचार्याः सन्ति। तेषां काव्योपरि पर्यालोचनं भविष्यति। अस्माकं कुलपति रवीन्द्रपण्डा महोदयः सन्ति तिरुपति जगन्नाथ विश्वविद्यालय कुलपति, तेषामपि आधुनिककाव्यधारा महती वर्तते। पर्यालोचनं भविष्यति अनेनैव क्रमेण। अस्तु, छात्राः गवेषकाः आचार्याः सर्वे सन्ति। व्यासश्री गवेषणाधारा गति अव्याहता अद्य सर्वेषामेव आशीर्वादेन। सर्वेभ्यः साधुवादं ज्ञापयामः। इदानीं शान्तिपाठस्य कालः समागतः। अस्माकम् उमाकान्तपण्डा महोदयः सम्प्रत्यन्ते शान्तिमन्त्रं प्रस्थापयति। श्री गुरुभ्यो नमः। हरिः ओम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम जहो शांति अंतरिक्षं शांति पृथ्वी शांति रापः शांति ओषधय शांति वनस्पतय शांति विश्वे देवा शांति ब्रह्मा शांति सर्वं शांति शांतिरेव शांति समा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः।